शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे सप्तदशोऽध्यायः। मैत्रेय उवाच निशम्य आत्मभुवा गीतं कारणं शङ्कया उज्झिताः ततः सर्वे न्यवर्तन्त त्रिदिवाय दिवौकसः। दितिः तु भर्तुः आदेशात् अपत्य परिशङ्किनी पूर्णे वर्षशते साध्वी पुत्रौ प्रसुषुवे यमौ। उत्पाता बहवः तत्र निपेतुः जायमानयोः दिवि भुवि अन्तरिक्षे च लोकस्य उरुभयावहाः। सह अचला भुवः चेलुः दिशः सर्वाः प्रज्वलुः। स उल्काः च अशनयः पेतुः केतवः च आर्तिहेतवः। ववौ वायुः सुदुस्पर्शः भूत्कारान् ईरयन् मुहुः उन्मूलयन् नगपतीन् वात्या अनीको रजः ध्वजः। उद्धसत्तडित् अम्भोद घटया नष्टभागणे व्योम्नि प्रविष्टतमसा न स्म व्यादृश्यते पदं। चुक्रोश विमना वार्धिः उदूर्मिः क्षुभित उदरः। स उदपानाः च सरितः चुक्षुभुः शुष्कपङ्कजाः। मुहुः परिधयः अभूवन् सराह्वोः शशिसूर्ययोः। निर्घाता रथ निर्ह्रादा विवरेभ्यः प्रजज्ञिरे। अन्तर्ग्रामेषु मुखतः वमन्त्यो वह्निम् उल्बणम्। सृगालः उलूकटङ्कारैः प्रणेदुः अशिवं शिवाः। सङ्गीतवद् रोदनवत् उन्नमय्य शिरोधरां व्यमुञ्चन् विविधा वाचः ग्रामसिंहाः। ततः ततः कराः च कर्कशैः क्षत्तः खुरैः घ्नन्तो धरातलम्।
खार्काररभसा मत्ताः पर्यधावन् वरूथशः रुदन्तो रासभत्रस्ता नीडाद् उदपतन् खगाः घोषे अरण्ये च पशवः शकृन्मूत्रम् अकुर्वत गावः अत्र सन् असृग्दोहाः तोयदाः पूयवर्षिणः व्यरुदन् देवलिङ्गानि द्रुमाः पेतुः विना अनिलं ग्रहान् पुण्यतमान् अन्ये भगनान् च अपि दीपिताः अतिचेरुः वक्रगत्या युयुधुः च परस्परं दृष्ट्वा अन्यान् च महा उत्पातान् अतत् तत्त्वविदः प्रजाः ब्रह्मपुत्रान् ऋते भीता मेनिरे विश्वसम्प्लवम् तौ आदिदैत्यौ सहसा व्यज्यमान आत्मपौरुषौ ववृधाते अश्मसारेण कायेन अद्रिपति इव दिवि स्पृशौ हेमकिरीटकोटिभिः निरुद्धकाष्ठौ स्फुरद् अङ्गदा भुजौ गां कम्पयन्तौ चरणैः पदे पदे कट्या सुकाञ्च्या अर्कम् अतीत्य तस्थतुः प्रजापतिः नाम तयोः एकार्षीद् यः प्राक् स्वदेहाद् यमयोः अजायत तं वै हिरण्यकशिपुं विदुः प्रजा यं तं हिरण्याक्षम् असूत साग्रतः चक्रे हिरण्यकशिपुः दोर्भ्यां ब्रह्मवरेण च वशे सपालान् लोकान् त्रीन् अकुतयः मृत्युः उद्धतः हिरण्याक्षः अनुजः तस्य प्रियः प्रीतिकृद् अन्वहं गदापाणिः दिवं यातः युयुत्सुः मृगयन् रणं तं वीक्ष्य दुस्सहजवं रणत्काञ्चन नूपुरं वैजयन्त्या स्रजा जुष्टम् अंस न्यस्तमहागदं मनोवीर्यवरः उत्सिक्तम् असृण्यम् अकुतो भयं भीता निलिल्यिरे देवाः तार्क्ष्यत्रस्ता इव आहयः स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् स इन्द्रान् देवगणान् क्षीबान् अपश्यन् व्यनदद्भृशम् ततः निवृत्तः क्रीडिष्यन् गम्भीरं भीमनिस्वनं विजगाहे महासत्त्वः वार्धिं मत्त इव द्विपः तस्मिन् प्रविष्टे वरुणस्य सैनिका यादः गणाः सन्नधियः ससाध्वसाः अहन्यमाना अपि तस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः स वर्षपूगान् उदधौ महाबलः चरन्महाः ऊर्मीन् श्वसन ईरितान् मुहुः मौर्व्या अभिजघ्ने गदया विभावरीम् आसेदिवान् तात पुरीं प्रचेतसः तत्र उपलभ्य असुरलोकपालकम् यादो गणानां ऋषभं प्रचेतसं
स्मयन् प्रलब्धुं प्रणिपत्य नीचवद् जगादमे देहि अधिराज संयुगम् त्वं लोकपालः अधिपतिः बृहच्छ्रवा वीर्यापहः दुर्मदवीरमानिनां विजित्य लोके अखिलदैत्यदानवान् यद् राजसूयेन पुरायजत्प्रभो स एवम् उत्सिक्तमदेन विद्विषा दृढं प्रलब्धः भगवान् अपां पतिः रोषं समुत्थं शमयन् स्वया धिया व्यवोचद् अङ्ग उपशमं गता वयं पश्यामि न अन्यं पुरुषात् पुरातनाद् यः संयुगे त्वां रणमार्गकोविदम् आराधयिष्यति असुर ऋषभ इह तं मनस्विनः यं गृणते भवादृशाः तं वीरम् आराध अभिपद्य विस्मयः शयिष्यसे वीरशये श्वभिः वृतः यः त्वद् विधानाम् असतां प्रशान्तये रूपाणि धत्ते सद् अनुग्रह इच्छया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये नाम सप्तदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे सप्तदशोऽध्यायः। मैत्रेय उवाच निशम्यात्मभुवा गीतं कारणं शङ्कयोज्झिताः ततः सर्वे न्यवर्तन्त त्रिदिवाय दिवौकसः दितिस्तु भर्तुरादेशाद् अपत्यपरिशङ्किनीं पूर्णे वर्षशते साध्वी पुत्रौ प्रसुषुवे यमौ उत्पाता बहवस्तत्र निपेतुर्जायमानयोः दिवि भुव्यन्तरिक्षे च लोकस्योरुभयावहाः सहाचला भुवश्चेलुर्दिश सर्वाः प्रज्वलुः सोल्काश्चाशनयः पेतुः केतवश्चार्तिहेतवः ववौ वायुः सुदुस्पर्शः भूत्कारानीरयन्मुहुः उन्मूलयन्नगपतीन् वात्यानीको रजोध्वजः ऊर्ध्वसत्तडिदम्भोदघटया नष्टभागने व्योम्नि प्रविष्टतमसा न स्म व्यादृश्यते पदम् चुक्रोशविमना वार्धिरुदूर्मिः क्षुभितोदरः सोदपानाश्च सरितः चुक्षुभुः शुष्कपङ्कजाः मुहुः परिधयो भूवन् सराह्वोः शशिसूर्ययोः निर्घाता रथनिर्ह्लादा विवरेभ्यः प्रजज्ञिरे अन्तर्ग्रामेषु मुखतो वमन्त्यो वह्निमुल्बणं सृगालोलूकटङ्कारैः प्रणेदुरशिवं शिवाः सङ्गीतवद्रोदनवद्दुन्नमय्य शिरोधरां व्यमुञ्चन् विविधा वाचो ग्रामसिंहांस्ततस्ततः खराश्च कर्कशैः क्षत्तः खुरैर्घ्नन्तो धरातलं खार्काररभसा मत्तः
भक्ताः पर्यधावन्वरूथशः रुदन्तो रासभद्रस्ता नीडादुदपतन् खगाः घोषेरण्ये च पशवः शकृन्मूत्रमकुर्वत गावोऽत्र सन्नसृग्दोहास्तो यदाः पूयवर्षिणः व्यरुदन् देवलिङ्गानि द्रुमाः पेतुर्विनानिलं ग्रहान् पुण्यतमानन्ये भगनांश्चापि दीपिताः अतिचेरुर्वक्रगत्या युयुधुश्च परस्परं दृष्ट्वान्यांश्च महोत्पातान् तत्तत्त्वविदः प्रजाः ब्रह्मपुत्रान् ऋते भीता मेनिरे विश्वसम्प्लवम् तावादिदैत्यौ सहसा व्यज्यमानात्मपौरुषौ ववृधाते श्मसारेण कायेनाद्रिपती इव दिवि स्पृशौ हेमकिरीटकोटिभिः निरुद्धकाष्ठौ स्फुरदङ्गदाभुजौ गां कम्पयन्तौ चरणैः पदे पदे कट्यासु काञ्च्यार्कमतीत्यतस्थतुः प्रजापतिर्नाम तयोरकार्षीद् यः प्राक्स्वदेहाद्यमयोरजायत तं वै हिरण्यकशिपुं विदुः प्रजा यं तं हिरण्याक्षमसूतसाग्रतः चक्रे हिरण्यकशिपुर्दोर्भ्यां ब्रह्मवरेण च वशे सपालान् लोकान् स्त्रीनकुतो मृत्युरुद्धतः हिरण्याक्षोऽनुजस्तस्य प्रियः प्रीतिकृदन्वहम् गदापाणिर्दिवं यातो युयुत्सुर्मृगयन् रणम् तं वीक्ष्य दुःसहजवं रणत्काञ्चननूपुरं वैजयन्त्यास्रजाजुष्टम् अंसन्यस्तमहागदं मनोवीर्यवरोत्सिक्तमसृण्यमकुतो भयं भीतानि लिल्गिरे देवास्तार्क्ष्यत्रस्ता इवाहयः स वै तिरोहितान् दृष्ट्वा महसा स्वेन दैत्यराट् सेन्द्रान् देवगणान् क्षीबानपश्यन् व्यनदद्भृशम् ततो निवृत्तक्रीडिष्यन् गम्भीरं भीमनिस्वनं विजगाहे महासत्त्वो वार्धिं मत्त इव द्विपः तस्मिन् प्रविष्टे वरुणस्य सैनिका यादो गणाः सन्नधियः ससाध्वसाः अहन्यमाना अपि तस्य वर्चसा प्रदर्शिता दूरतरं प्रदुद्रुवुः स वर्षपूगानुदधौ महाबलश्चरन्महोर्मीञ्छ्वसनेरितान्मुहुः मौर्व्याभिजघ्ने गदया विभावरीमासे दिवांस्तातपुरीं प्रचेतसः तत्रोपलभ्यासुरलोकपालकं यादो गणानां वृषभं प्रचेतसं स्मयन् प्रलब्धुं प्रणिपत्यनीचवज्जगाद मे देह्यधिराजसंयुगम् त्वं लोकपालोऽधिपतिर्बृहच्छ्रवा वीर्यापहो दुर्मदवीरमानिनां विजित्य लोकेऽखिलदैत्यदानवान् यद्राजसूयेन पुरायजत्प्रभो स एवमुत्सिक्तमदेन विद्विषा दृढं प्रलब्धो भगवानपां पतिः रोषं समुत्थं शमयन् स्वया धिया व्यवोचदङ्गोपशमं गता वयं पश्यामि नान्यं पुरुषात् पुरातनाद् यं संयुगे त्वां रणमार्गकोविदम्
आराधयिष्यत्यसुरर्षभेहितं मनस्विनोऽयं गृणते भवादृशाः तं वीरमारादभिपद्य विस्मयः शयिष्यसे वीरशयेष्वभिर्वृतः यस्त्वद्विधानामसतां प्रशान्तये रूपाणि धत्ते सदनुग्रहेच्छया। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षदिग्विजये नाम सप्तदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।